महाधिपत्यमाधिपत्यं मे महाधिपत्यं चाधिपत्यं मे महाधिपत्यं चाधिपत्यमाधिपत्यं च मे मे चाधिपत्यमाधिपत्यं च मे आधिपत्यमित्याधिपत्यं च मे मे मन्यं मे तत मे मन्युः मे मन्यं मे मन्यश्च च मन्यं मे मन्यश्च मन्युश्च मे मे च मन्यं मन्युश्च मे मे च मे भामो भामो मे च मे भामः भामो मे भामश्च च भामो मे भामश्च भामश्च च भामो भामश्च मे च भामो भामश्च मे च मे मोमो मे मश्च चामो मे मश्च मश्च चामो मश्च मे चामो मश्च मे च मे भो भो मे च मे भो भो मे भश्च चाम भो मे भश्च भो भश्च मे चाम भो भश्च मे जयमा जयमा मे च मे जयमा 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 मे जयमा च जयमा मे जयमा च जयमा च जयमा जयमा च मे जयमा जयमा च मे महिमा महिमा मे च मे महिमा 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 मे महिमा च महिमा मे महिमा च महिमा महिमा च मे च महिमा महिमा च मे च मे महिमा महिमा मे च मे महिमा महिमा मे महिमा च महिमा मे महिमा च महिमा च महिमा महिमा च मे च महिमा महिमा च मे प्रतिमा प्रतिमा मे च मे प्रतिमा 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 मे प्रतिमा च प्रतिमा मे प्रतिमा च प्रतिमा प्रतिमा च मे प्रतिमा प्रतिमा च मे च मे वस्मा वस्मा मे च मे वस्मा वस्मा मे वस्मा च वस्मा मे वस्मा च वस्मा च वस्मा वस्मा च मे च वस्मा वस्मा च मे च मे द्राघुजा द्राघुजा मे च मे द्राघुजा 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 मे द्राघुजा च द्राघुजा मे द्राघुजा च द्राघुजा द्राघुजा च मे द्राघुजा द्राघुजा च मे वृद्धं वृद्धं मे च मे वृद्धं मे वृद्धं वृद्धं मे वृद्धं च वृद्धं मे वृद्धं च वृद्धं वृद्धं च मे च वृद्धं वृद्धं च मे च मे वृद्धिर् वृद्धिर् मे च मे वृद्धिर् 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 मे वृद्धिश्च वृद्धिर् मे वृद्धिश्च वृद्धिश्च वृद्धिर् वृद्धिश्च मे च वृद्धिर् वृद्धिश्च मे सत्यं सत्यं मे च मे सत्यं मे सत्यं सत्यं मे सत्यं च सत्यं मे सत्यं च सत्यं सत्यं च मे च सत्यं सत्यं च मे च मे श्रद्धा श्रद्धा मे च मे श्रद्धा श्रद्धा मे श्रद्धा च श्रद्धा मे श्रद्धा च श्रद्धा श्रद्धा च मे च श्रद्धा श्रद्धा च मे जगत् जगन् मे च मे जगत् जगन् मे जगच्च जगन् मे जगच्च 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 मे च जगत् जगच्च मे धनं धनं मे च मे धनं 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 मे धनं च धनं मे धनं च धनं धनं च मे च धनं धनं च मे च मे वशो वशो मे च मे वशः वशो मे वशश्च वशो मे वशश्च वशश्च वशो वशश्च मे च वशो वशश्च मे त्रिशिष्ट मे च मे त्रिशिः त्रिशिष्ट मे त्रिशिष्ट त्रिशिष्ट मे त्रिशिष्ट त्रिशिष्ट मे त्रिशिष्ट मे च मे क्रीडा क्रीडा मे च मे क्रीडा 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 मे क्रीडा च क्रीडा मे क्रीडा च क्रीडा च क्रीडा क्रीडा च मे च क्रीडा क्रीडा च मे मोदो मोदो मे च मे मोदः मोदो मोदो मे मोदश्च मोदो मे मोदश्च मोदो मोदश्च मे च मोदो मोदश्च मे च मे जातं जातं मे च मे जातं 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 मे जातं च जातं मे जातं च जातं च जातं जातं च मे च जातं जातं च मे दृश्यमानं दृश्यमानं मे च मे दृश्यमानं मे दृश्यमानं दृश्यमानं मे दृश्यमानं च दृश्यमानं मे दृश्यमानं च दृश्यमानं च दृश्यमानं दृश्यमानं च मे च दृश्यमानं दृश्यमानं च मे च मे सोक्तं सोक्तं मे च मे सोक्तं मे सोक्तं सोक्तं मे सोक्तं च सोक्तं मे सोक्तं च सोक्तं च सोक्तं सोक्तं च मे च सोक्तं सोक्तं च मे सोक्तं च मे च मे सुकृतं सुकृतं मे च मे सुकृतं सुकृतं मे सुकृतं च सुकृतं मे सुकृतं च सुकृतं च सुकृतं सुकृतं च मे सुकृतं सुकृतं च मे सुकृतं मे वित्तं वित्तं मे वित्तं मे वित्तं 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 मे वित्तं च
वित्तं वित्तं च मे च वित्तं वित्तं च मे वेद्यं वेद्यं मे च मे वेद्यं मे वेद्यं वेद्यं मे मे वेद्यं च वेद्यं मे मे वेद्यं च वेद्यं वेद्यं च मे च वेद्यं वेद्यं च मे च मे भूतं भूतं मे च मे भूतं मे भूतं भूतं मे भूतं च भूतं मे भूतं च भूतं च भूतं भूतं च मे च भूतं भूतं च मे भविष्यत् भविष्यन् मे भविष्यत् मे भविष्यत् भविष्यन् मे भविष्यत् च भविष्यन् मे भविष्यत् च भविष्यत् भविष्यत् च मे भविष्यत् भविष्यत् च मे च मे सुखं सुखं मे च मे सुखं मे सुखं सुखं मे सुखं च सुखं मे सुखं च सुखं च सुखं सुखं च मे सुखं सुखं च मे सुखमिति सुखं च मे च मे सुपथं सुपथं मे च मे सुपथं मे सुपथं सुपथं मे सुपथं च सुपथं मे सुपथं च सुपथं च सुपथं सुपथं च मे च सुपथं सुपथं च मे सुपथं च मे च तमर्थवर्थं मे च तमर्थं अर्थवर्थं मे मार्थं च अर्थं मे मार्थं च अर्थवर्थं च मे च अर्थवर्थं च मे अर्थर्मे मरुद्धिश्च तद्धर्मे मरुद्धिश्च अर्थश्च तद्धरुद्धिश्च मे तद्धरुद्धिश्च मे च मे गुप्तं गुप्तं मे च मे गुप्तं मे गुप्तं गुप्तं मे गुप्तं च गुप्तं मे गुप्तं च गुप्तं गुप्तं च मे च गुप्तं गुप्तं च मे गुप्तं मे च मे गुप्तिः गुप्तं मे गुप्तिश्च गुप्तं मे गुप्तिश्च गुप्तिश्च मे च गुप्तिश्च मे च मे वदन् वदन् मे च मे मतिः मदन् मदन् मे मतिश्च मदन् मे मतिश्च मतिश्च मदन् मतिश्च मे च मदन् मतिश्च मे सुमतिः सुमतिर्मे च मे सुमतिः सुमतिः सुमतिर्मे सुमतिश्च सुमतिर्मे सुमतिश्च